यतन्तो योगिनश्चैनः पश्यन्त्यात्मनि अवस्थितं जतन्तो प्रकृतात्मान नैन पश्यन्त्यचेतसः जदादित्यं गतो तेजो जगद्भासो यतेऽखिलं जचन्द्रोमसि जच्चाग्नौ तत्तेजं विद्धि मामकम् कामाविश्यश्च भूतानि धारयामह्यमोजसाम् पुष्पामि चौषधि शरवा सोम भूत्वा रसात्मकः अहं वैश्वानरं भूत्वा प्राणिनां देहमाश्रितः प्राणोपानो समाजुक्तः पञ्चामन्नः चतुर्विधम् श्रवाश्य चाहं पुदिसन्न विष्णो मतः श्रुतिज्ञानः पोहनं च वेदैश्च सर्वैः रहमेव वेद्यो वेदान्त क्रतुवे विदे वेद चाहं वावीमं पुरुषौ लोके क्षरश्चां क्षरहेव चो क्षरः सर्वाणि भूतानि कुटस्थोक्षर उच्यते उत्तमः पुरुषोस्तन्यः परमात्मन् तु दारुतः जो लोकं त्रयमाविश्य विभरतो व्ययैश्वरः यस्मात्क्षरो मतीतोऽहं अक्षरादपि चोत्तमः अतोऽस्मि लोकवेदे च प्रथितः पुरुषोत्तमः जो मामेवं वशं मूढो जानाति पुरुषोत्तमम्